सिमरन् भवती प्रार्थनां करोतु। आम् आगमिष्यामि। एवं करोतु करोतु। महेश्वरा व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रारं च प्रणतोत्रयं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं वयम् आरम्भं कुर्मः। तत्र एवमस्ति, कियत्पर्यन्तम् आगतमासीत् अस्माकम्? कुत्र स्मः वयं? 2069 इति अभवत्। एवं पुस्तकं मम लैपटॉप परिवर्तनं मम ह्यः सायं मम ओरिजिनल लैपटॉप समस्या जाता, तेन अहम् अपर लैपटॉप तः कार्यं कुर्वन् अस्मि। तेन मम पेन ड्राइव मध्ये अस्ति भवतां टेक्स्ट इत्यादिकम्। एकनिमेषः। एकनिमेषः। अस्तु, 2048। ओके ओके, 2048 सत्यं न? 2071 सॉरी 74 72 इति प्रति 72 प्रचलति। एवं ज्ञातं मया ज्ञातम्। आरम्भं कुर्मः। तर्हि किं सूत्रमस्ति अग्रे अस्माभिः करणीयमस्ति? एतत् 73 पादशतस्य संख्यादेर्विप्सायां वुन् लोपश्च इति सूत्रं करणीयमस्ति। 72 न अभवत् न, 71 अभवत् न? एवं वा? अभिजितः इति वर्णः। अभिजित् इति तद् अभवत्। अभिजित्, ओ रैट् ओके। तत्र किमपि नास्ति भूत्, तद् किमस्ति, ज्ञादयस्तद्राजाः इति। ज्ञादयस्तद्राजाः इति तद्राजसंज्ञा भवति तत्र। ज्ञातः ज्ञादयः तद्राजसंज्ञाः भवन्ति। ज्ञातयः इति तत्र किमस्ति, कुतः आरभ्य कियत्पर्यन्तम्? इदानीं पूर्वोक्त सूत्रपर्यन्तम्, अर्थात् पूगान्यः इत्यारभ्य उक्ताः संज्ञा एतत् संज्ञाः स्युः इति उक्तम्। तत्र पूगादिति विहितस्य ञस्य तद्राजत्वात् बहुत्वे लुक् इति तत्र तद्राजसंज्ञा विधीयते। पूगान्यः इत्यारभ्य उक्ताः एतत् संज्ञाः स्युः, ततः आरभ्य एतावत् पर्यन्तं कियत् पूगान्यः इति सूत्रात् आरभ्य एतावत् पर्यन्तं ये प्रत्ययाः उक्ताः सन्ति तत्र विहितः प्रत्ययानां उक्ताः एतत् संज्ञाः स्युः इत्यत्र इति अस्ति। तेन किं भवति? तद्राजसंज्ञा भवति। तद्राजसंज्ञा भवति चेत्
तत्र किं भवति तद्राजसंज्ञा भवति चेत् तत्र प्रत्ययस्य लुक्लोपः भवति बहुवचने तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति तत्र नियमः अस्ति तेनैव अस्त्रियाम् इति बहुषु लुक् भवति बहुवचने तद्राजसंज्ञकस्य बहुवचने किं भवति लुक् लोपः भवति लुक् लोपः भवति इति नियमः तत्र तर्हि लुक् लोपः भवति चेत् तत्र किं भवति तत्र तदेव तत्र लोहितध्वज्यः इति तत्र प्रयोगः भवति खलु एकवारं पश्यतु तत्र वयं पठितवन्तः तत्र एकनिमेषः पूगान्यो प्रमाण तत्र अस्ति ग्रामणे पूर्वादि तत्र कथं रूपं भवति लौहितध्वज्यः इति प्रयोगः भवति तत्र किमर्थं ञ इति प्रत्ययः भवति तर्हि ञित् अस्ति इति कृत्वा आदिवृद्धिः अपि भवति तर्हि तस्य ञित् प्रत्ययस्य ञ प्रत्ययस्य लोपः भवति लुक् लोपः भवति लुक् लोपः भवति चेत् निमित्तापाये नैमित्तिकस्यापि अपायः इति कृत्वा आदिवृद्धि इत्यादिकमपि तत्र न भवति पुनः किं भवति लौहितध्वज्यः लौहितध्वज्यौ लोहितध्वजाः इति सिद्धरूपं भवति एकवचनं लौहितध्वज्यः द्विवचनं लौहितध्वज्यौ बहुवचने एवं नियमः भवति तत्र तत्र ध्वज्य इत्यादि ञ इत्यादि प्रत्ययानां तत्र तद्राजसंज्ञा भवति तद्राजसंज्ञा भवति चेत् तेनैव तत्र तद्राजस्य बहुषु तेनैव स्त्रियाम् इति बहुषु लुक् लोपः भवति लुक् लोपः भवति प्रत्ययस्य लुक् लोपः भवति तद्राजसंज्ञकस्य तर्हि तत्र तद्राजसंज्ञकस्य लुक् लोपः भवति चेत् किं भवति लोहितध्वज इति शब्दात् ञ आसीत् पूर्वं तस्य ञ प्रत्ययस्य लुक् लोपः भवति चेत् पूर्वमिव लोहितध्वजः इति भवति आदिवृद्धि पुनः न भवति किमर्थं तत्र प्रत्ययस्य लुक् लोपः जातः प्रत्ययलोपे प्रत्ययलक्षणं नास्ति तत्र लुक् लोपः भवति खलु प्रत्ययस्य लुक् सुलुलुपः इति सूत्रं स्मरन्तु तावदेव एवं पूर्वोक्त कपोत तत्र कपोतपाक्यः कपोतपाकाः इति भवन्ति कौञ्चायनाः भवन्ति वृद्धायनाः भवन्ति तत्सर्वं पूर्वम् अस्माभिः पठितमस्ति तत् केवलं बहुवचने तत्र प्रत्ययलोपः भवति इति एतस्य अर्थः पादशतस्य संख्यादेः वीप्सायां वुन् लोपश्च इति अग्रिमं सूत्रं सूत्रं बहु दीर्घं सूत्रमस्ति दीर्घं सूत्रं तत्र तत्र किमस्ति पादशतस्य संख्यादेः संख्यादेः वीप्सायां वुन् लोपश्च इति तत्र दृश्यते पदच्छेदः तु एवं भवति पादशतस्य संख्यादेः वीप्सायां वुन् लोपः च इति पदच्छेदः वुन् लोपः च इति पदच्छेदः पादशतस्य संख्यादेः वीप्सायां वुन् लोपः च इति पदच्छेदः तत्र एवमस्ति अनुवृत्ति इति तथा नास्ति अधिकाराः सूत्राणि सन्ति तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि अधिकारसूत्राणि तत्र भवन्ति तत्र एतस्य सूत्रस्य वैशिष्ट्यं नाम भवन्तः सूत्रसंख्या पश्यतु इदानीं तृतीयपादः समाप्तः चतुर्थपादस्य आरम्भः जातः अर्थात् पञ्चमाध्यायस्य चतुर्थपादः आरभ्यते इतः तेन किञ्चित् वैशिष्ट्यमस्ति इति एतस्य सूत्रस्य एकं वैशिष्ट्यम् अन्तिमपादः एतेन सह अस्माकम् एतत् प्रकरणं समाप्तं भवति तत्र अधिकसूत्राणि न सन्ति किञ्चित् 6-7 लोपवचनम् तत्र किञ्चित् विवरणं द्रष्टव्यं भवति अथ पञ्चमाध्यायस्य चतुर्थपादारम्भः इति मनोरमा तत्र अथ पञ्चमाध्यायस्य चतुर्थपदप्रारम्भः पादशतस्य संख्यादेर्वीप्सा पादश्च तत्र किमस्ति पादश्च
तत्र पादश्च शतं चेति पादश्च शतं चेति समाहारद्वन्द्वः षष्ठी इति भवति। तत्र इतः तस्य विवरणस्य आरम्भः भवति। विषयः एषः अस्ति। तत्र एतस्य सूत्रस्य किं भवति अर्थः नाम पादशतस्य इति तत्र किमस्ति पादस्य पुनः किं तत्र यत्र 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 वीप्सा भवति तत्र वीप्सा यत्र यत्र भवति तत्र अत्र प्रथमम् एतद् वक्तव्यमस्ति तत्र यः लोपः अत्र उच्यते सः लोपः लोपवचनम् अनैमित्तिकत्वार्थम् इति उक्तम्। अत्र यः लोपः भवति सः लोपः कमपि निमित्तं कृत्वा नास्ति इति। तदनन्तरं वयं चर्चायाम् अहं वदामि, तत्र विशेषतया वदामि। तेन कारणेन तेन तस्य वाक्यस्य आशयः नाम अत्र यद् लोपः यः लोपः भवति तत्र किं नास्ति इति निमित्तम् आश्रित्य नास्ति इति। निमित्तम् आश्रित्य नास्ति इति कृत्वा तत्र स्थानिवद् भावः न भवति इति। तत्र सूत्रस्य सामान्यार्थः तु एवं भवति। एकवारं पश्यामः। संख्यावाचकशब्दपूर्वकात् पादशब्दात् शतशब्दात् च वीप्सा विशिष्टार्थवृत्तेः स्वार्थे वुन् प्रत्ययः स्यात् प्रकृतेः अन्त्यस्य लोपः च इत्यर्थः। प्रकृतेः अन्त्यस्य लोपः च तत्र मनोरमायाम् अर्थः अस्ति। एकवारं पश्यामः। अत्र पश्यतु। संख्यावाचकशब्दपूर्वात् पादशब्दात् अनन्तरं शतशब्दात् च किं भवति इति उक्तं। तत्र संख्यापूर्वकपादशब्दः पूर्वं संख्यावाचकशब्दः भवति, तदनन्तरं पादशब्दः भवति अथवा शतशब्दः भवति। तस्मात् वीप्सा विशिष्टार्थवृत्ति। वीप्सा विशिष्टार्थवृत्ति नाम किमस्ति? वीप्सा नाम किमस्ति? क्रियासाकल्येन सम्बन्धुम् इच्छा वीप्सा। क्रियासाकल्येन वारं वारम् इत्यादिकं वयं वदामः खलु। क्रियासाकल्यं भवति यत्र क्रियासाकल्येन सम्बन्धुम् इच्छा वीप्सा। वीप्सा विशिष्टार्थवृत्तेः स्वार्थे वुन् प्रत्ययः स्यात्। अनन्तरं प्रकृतेः तत्र प्रकृति प्रातिपदिकं यद् भवति तस्य अन्त्यस्य लोपः च इति अर्थः। यदि तत्र एवं तत्र प्रकृतेः अन्त्यस्य लोपः च इत्यर्थः। तर्हि विशेष विधेयांशः इति विषयद्वयम्। एकं तत्सु वुन् प्रत्ययः अपि विधीयते अत्र, अनन्तरं प्रकृतेः अन्त्यस्य लोपः अपि विधीयते। प्रकृतेः अन्त्यस्य लोपः अपि विधीयते। प्रकृतेः इति प्रातिपदिकस्य अन्तिमवर्णस्य लोपः भवति इत्यर्थः। प्रत्ययः तु स्वार्थे अस्ति। तर्हि संख्यावाचकशब्दपूर्वकात् पादशब्दात् शतशब्दात् च वीप्सा विशिष्टार्थवृत्तेः स्वार्थे वुन् प्रत्ययः स्यात्, प्रकृतेः अन्त्यस्य लोपः अपि स्यात्। पश्यतु, तत्र अग्रिमविवरणं करोमि ततः पूर्वं तत्र किञ्चित् वयम् उदाहरणं पश्यामः। तत्र द्विपदिकाम् इति एकम् उदाहरणमस्ति एतस्य। द्विपदिकाम् इति यथा कार्षापणविषयः तत्र एवमस्ति। द्वौ पादौ ददाति इत्यर्थः। द्वौ पादौ ददाति। पादौ इति 1/4। द्वौ पादौ इत्युक्ते 1/4 1/4 अर्धं ददाति इत्यर्थः। द्वौ पादौ ददाति इति तत्र उच्चारणशैली, कथनशैली। तत्र वीप्सा अस्ति। द्वौ इति वीप्सा अस्ति। द्वौ पादौ ददाति इत्युक्ते किं वदामः? द्वौ 1/4 इति इत्युक्ते तत्र 1/2 ददाति इत्यर्थः भवति। तर्हि तदेव अस्ति। दो चतुर्थांशः। वस्तुतः दो तद् चतुर्थांशः ददाति इति अस्ति। अत्र द्वि औ अस्ति, पाद औ अस्ति। तर्हि द्विपाद इति भवति। द्विपाद इति भवति।
ततः तत्र पश्यतु संज्ञापूर्वपदमस्ति, द्वि इति संज्ञापूर्वपदमस्ति, तदनन्तरं तत्र पादशब्दः अस्ति, तर्हि द्वि इति संज्ञापूर्वकशब्दः अस्ति, पादशब्दः अस्ति, तर्हि तस्मात् किं भवति, वीप्सा विशिष्टार्थः अस्ति, द्वौ द्वौ इति वीप्सा अस्ति तत्र, तर्हि वीप्सा विशिष्टार्थवृत्तिः अस्ति, तर्हि एतत् सर्वमस्ति चेत् तस्मात् स्वार्थे वुन् प्रत्ययः भवति। तर्हि द्विपाद द्विपाद वुन् इति भवति। द्विपाद वुन् इति भवति चेत् नकारस्य लोपः भवति, वु भवति, युवोरनागौ इति अकादेशः भवति, युवोरनागौ इति अकादेशः भवति। तर्हि द्विपाद अक इति भवति, रैट्, द्विपाद अक इति भवति। इदानीं सूत्रे अपरः अपि विधेयांशः अस्ति। कः विधेयांशः अस्ति सूत्रे? अन्त्यस्य वर्णस्य लोपः भवति इति अस्ति। अर्थात् द्विपाद शब्दस्य दकार उत्तर अकारस्य लोपः भवति इति अस्ति। तत्र दकार उत्तर अकारस्य लोपः भवति इति अस्ति। अत्र काचित् चर्चा अस्ति, अत्र काचित् चर्चा भवति। किमर्थं चर्चा भवति? तत्र अकारस्य लोपः किमर्थं विशेषेण तत्र करणीयः अस्ति? अन्यदापि अक इति भवति चेत्, अक इति भवति चेत् तद् निमित्तीकृत्य अ इति निमित्तीकृत्य यस्येति च इति सूत्रेण द्विपाद शब्दस्य अन्तिम अकारस्य लोपः भवत्येव। यस्येति च इति सूत्रेण अकारस्य लोपे प्राप्ते सति पुनः सूत्रे विशेषरूपेण तत्र अन्तिमवर्णस्य लोपविधानं किमर्थं, तद्व्यर्थमस्ति खलु इति प्रश्नः अस्ति। कारणं तत्र स एकः विषयः, अन्यथा एतावत्पर्यन्तं तु तथा उक्तं नास्ति। तथा तु एतावत्पर्यन्तं यस्येति च इति सूत्रेण तदेव तत्र मनोरमायां ननु पुनः अकादेशे सति यस्येति च इत्येव लोपसिद्धेः इह लोपविधिः व्यर्थः। पुनः लोपविधिः किमर्थं? सूत्रे किमस्ति? प्रकृतेः अन्त्यस्य लोपः च इति अर्थः इति उक्तं। प्रकृतेः अन्तस्य लोपः च इति अत्र उक्तमस्ति। एतस्य आवश्यकता का इति प्रश्नः। कारणं तद्विनापि यस्येति च इति सूत्रेण भवति इति उक्तं। तर्हि तत्र तस्य कारणं वदति लोपवचनम् अनैमित्तिकत्वाद् अर्थम् इति। तत्र लोपवचनं किमर्थं दत्तं? यदा यस्येति च इति लोपः, यस्येति च इति सूत्रेण लोपः भवति, तत् परनिमित्तम् आश्रित्य भवति। अर्थात् अक इत्यस्य अकारं निमित्तीकृत्य यस्येति च इति सूत्रेण लोपविधिः भवति। तदेव परनैमित्तिकं भवति। तद् लोपवचनं परनिमित्तमस्ति तत्र। अर्थात् प्रकृति द्विपाद, तदनन्तरम् अक, तस्मिन् अक इति प्रत्यये यः अकारः भवति आदौ तं निमित्तीकृत्य, तम् अकारं निमित्तीकृत्य यस्येति च इति सूत्रेण तत्र प्रातिपदिकस्य प्रकृतेः अन्तिमवर्णस्य अन्तिम अकारस्य लोपः भवति इति नियमः। तर्हि तत्र परनिमित्तीकरणम् अस्ति। तत्र परनिमित्तकतया अस्ति चेत् तत्र किं भवति? यस्येति च इति सूत्रेण तत्र किं भवति? लोपस्य परनिमित्तकत्वम् अस्ति इति कृत्वा तस्य किं भवति? यदि परनिमित्तकलोपं भवति चेत् तत्र स्थानिवद्भावः भवति। स्थानिवद्भावः अचपरस्मिन् पूर्वविधौ इति तत्र स्थानिवत्वात् किं भवति? पादः पतिति पदादेशः न स्यात् इत्यर्थः। तर्हि पदादेशः तत्र आवश्यकः, पदादेशः अन्यथा न भवति इति। तत्र वुन् प्रत्ययस्य तत्र यदा परनिमित्तकं भवति चेत् तत्र किं भवति? तत्र अचपरस्मिन् पूर्ववधौ इति तत्र नियमः भवति। तस्मात् तेन नियमेन तत्र पादशब्दस्य स्थाने पादः पत् इति आदेशः भवितुं तत्र समस्या न भवति इत्याशयः। तत्र तेन किं भवति? द्विपाद इति द्विपाद अक, तत्र द्विपाद अक इति भवति। द्विपाद अक इत्यस्य पुनः द्विपाद अक इति भवति। तस्य पुनः पादः पत् इति सूत्रेण तत्र द्विपद इति भवति, पदादेशः भवति। पदादेशः भूत्वा तत्र द्विपद इति शब्दात् पुनः द्विपदिका प्रत्ययस्तात् पूर्वस्य टापु प्रत्ययः भवति। प्रत्ययस्तात् पूर्वस्य इदाप्यसुपः इति सूत्रेण तत्र एतत् सर्वं भूत्वा
द्वितीय एकवचनं रूपं तत्र दत्तमस्ति द्विपदिकाम् इति तत्र रूपं दत्तमस्ति। एषः विषयः अस्ति तत्र, तदर्थमेव लोपवचनं तत्र विशेषतया कृतमस्ति। तदेव ननु पुनः अकादेशे सति यस्येति च इत्येव लोपसिद्धेः, एतदेव अहं पठन् अस्मि। एतदेव मनसि निधाय आचार्यः, एतावत् मनसि निधाय अत्र आचार्यः उक्तवान् लोपवचनम् अनैमित्तिकत्वार्थम् इति, एतं वाक्यमेव। अतः न स्थानिवत्, अचः परस्मिन् पूर्वपदे न स्थानिवत्, तेन पादः पद् इति तत्र प्राप्तिः भवति, अन्यथा तत्र प्राप्तिः न भवति, अन्यथा तत्र तस्य प्राप्तिः न भवति। तर्हि तदेव तत्र मनसि निधाय आचार्यः लोपवचनम् अनैमित्तिकार्थमिति, यस्येति च इति लोपस्य परनिमित्तकस्य परस्मिन् इति स्थानिवत्वात् पादः पद् इति पदादेशः पुनः न स्यात्। तत्र अस्य तु लोपस्य परनिमित्तकत्व अभावेन स्थानिवत्व अप्रसक्तात् पद्भावः निर्बाधः इति तस्य आशयः। एवं भवति। तेन इदानीं रूपं किं भवत्, तत्र द्वौ पादौ ददाति इति द्विपदिकाम् इति, तत्र वैशिष्ट्यं नाम द्वितीय एकवचनस्य रूपं दत्तमस्ति तत्र द्विपदिकाम् इति। एवमेवं द्वौ शतं, द्वे शतम् इति, न द्वे शतं दत्तमिति ददाति इति तत्र द्विशतिकाम् इति, द्वे शते ददाति, द्वे शते ददाति इत्यर्थे तत्र द्विशतिकाम् इत्यपि रूपं भवति। तत्र पुनः तत्र इतोपि एकः विषयः अस्ति, वीप्सा। तत्र एवमस्ति, तदेव तद्धितार्थ इति, एतस्य वाक्यस्यापि किञ्चित् विवरणं करणीयमस्ति। तद्धितार्थ इति समासे कृते प्रत्ययः इति। तत्र तद्धितार्थसमासः कथं भवति इति एकः प्रश्नः अस्ति। कुत्रापि मनोरमायां विवरणं दत्तमस्ति वा इति पश्यन् अस्मि। न च वीप्सायाः प्रकृत्यर्थविशेषणतया गुणः अर्थाभावात् कथम् इह तद्धितार्थ इति समासः भवति। वुन् इति प्रत्ययः अस्ति। वुन् इति प्रत्ययः अत्र स्वार्थे अस्ति। वुन् इति प्रत्ययः स्वार्थे अस्ति। तर्हि द्वौ पादौ इति तत्र समासः भवति। कीदृशः समासः भवति, कथं समासः भवति? तद्धितार्थ उत्तरपद समाहारे च इति सूत्रेण तत्र समासः भवति। तर्हि प्रश्नः एषः अस्ति, वुन् प्रत्ययः तत्र अस्ति, तस्य तद्धितार्थः तु नास्ति, तद्धितार्थः तत्र नास्ति। तर्हि वुनः अर्थाभावात् कथमिह तद्धितार्थ इति समास इति वाच्यम्। तर्हि वुनः द्योतकतया द्योत्यार्थेनैव अर्थवत्वात् इति तत्र एकं विवरणं दत्त्वा आचार्यः तं विषयं तत्र समापयति। तद्धितार्थः डैरेक्ट् नास्ति, परन्तु तत्र तद्धितार्थः द्योतितः भवति। पुनः द्योतकतया द्योत्यार्थेनैव अर्थवत्वात् इति। वस्तुतः साक्षात् तत्र स्वार्थः अस्ति, परन्तु तत्र एक द्योतकत्वम् आरोप्य तत्र समासः क्रियते। अन्यथा समासः न भवति। अन्यथा तत्र समासः भवितुं नार्हति, कारणं तत्र तद्धितार्थः तु नास्ति। परन्तु तद्धितार्थे तदेव मनोरमाकारः वदति, तत्र तद्धितार्थसमासः न भवति इति न वाच्यं। पुनः द्योतकतया द्योत्य अर्थेनैव अर्थवत्वादिति एकं किञ्चिदेवम् एकं वर्णनं कृत्वा आचार्यः तं विषयं परिष्करोति तत्र। अस्तु नाम अग्रे गच्छामः।
विषयः एषः अग्रिमः अत्र अस्ति। तत्र एतस्मिन् सूत्रे पादशतग्रहणम् अनर्थकम् इति वार्तिककारः। कारण एवं पादशब्दस्य प्रयोगे अथवा शतशब्दस्य प्रयोगे एव वुन् प्रत्ययः भवति इति तु न दृश्यते। यथा कालान्तरे तदा अन्यत्रापि दर्शनात् इति अस्ति। तस्मात् तत्र तस्य किं भवति, प्रत्याख्यानं करोति वार्तिककारः। सूत्रे पादशब्दस्य तथा शतशब्दस्य ग्रहणम् अनर्थकमस्ति अन्यत्रापि दर्शनात् इति। अन्यत्रापि दर्शनात् इति तत्र पश्यतु, द्विमोदकिकाम् इति एकम् उदाहरणं ददाति। द्विमोदकिकाम् इति उदाहरणं ददाति। तत्र पश्यतु, मोदकशब्दः अस्ति, मोदकशब्दः अस्ति, न तु शतशब्दः न तु पादशब्दः। तथापि तथा रूपं दृश्यते लोके, प्रयोगे दृश्यते। प्रयोगे दृश्यते इति कृत्वा द्वि मोदके द्वे मोदके ददाति इत्यर्थे द्विमोदककाम् इति प्रयोगः अस्ति। द्विमोदकिकाम् इति प्रयोगः अस्ति। द्वे तत्र कुत्र संख्याशब्दः पादशब्दः अस्ति, कुत्र शतशब्दः अस्ति, पादशब्दः अपि नास्ति, शतशब्दः अपि नास्ति। तथापि तत्र किमस्ति, वुन् प्रत्ययः आगतः अस्ति। तर्हि तद्दृष्ट्वा वार्तिककारस्य मतमस्ति, अस्मिन् सूत्रे पादशब्दस्य पादशतग्रहणम् अनर्थकम् इति। तद् नास्ति चेदपि चलति, अर्थात् तथा रूपाणि दृश्यन्ते इति। पादशतग्रहणम् अनर्थकम् इत्येव उक्तवान्। ग्रहणम् एकेन प्रकारेण अनावश्यकम् अस्ति इति कथनस्य आशयः। अन्यत्रापि कारणं हेतुः अन्यत्रापि दर्शनात् अन्यत्रापि दृश्यते तथा इति कृत्वा तत्र द्विमोदकिकाम् इति अस्ति। द्विमोदकिका द्वे मोदके ददाति इति अर्थे द्विमोदकिकाम् इति शब्दः भवति। मोदकः इति पुल्लिङ्गे वयं स्वीकुर्मः, मोदकः इति मोदकौ इति भवति, द्वौ मोदकौ इति भवति। नपुंसकलिङ्गं स्वीकुर्मः, द्वे मोदके इति भवति। तावदेव। दण्डव्यवसर्गयोश्च इति अग्रिमं सूत्रम्। दण्डव्यवसर्गयोश्च। दण्डः व्यवसर्गः नाम दानम् इत्यर्थः। दण्डव्यवसर्गयोः इति। व्यवसर्गः नाम दानम्, व्यवसर्गो दानम् इत्यर्थः। तत्र पुन् प्रत्ययविधायकं सूत्रम्। वुन् प्रत्ययविधा पादशब्दस्य संख्यातेः वुन् लोपश्च इति अनुवर्तते। पादशब्दस्य संख्यातेः वुन् लोपश्च इति अनुवर्तते। वुन् संख्यातेः पादशब्दात् दण्ड व्यवसर्गयोर्गम्ययोः। यत्र दण्डार्थः गम्यते, यत्र दानार्थः गम्यते, तत्र किं भवति, तत्र वुन् प्रत्ययः स्यात्, प्रकृतेः अन्तलोपश्च इत्यर्थः। दण्डनं दण्डः अर्थात् यदा बलात्कृत्य द्रव्यग्रहणं, कस्यापि सकाशात् बलेन यदि द्रव्यं गृह्णाति तस्य दण्डः इति उच्यते। यदा वयं फैन् इति वदामः खलु, फैन् इति दण्डः। यदा किमपि कार्यं समये न करोति अथवा दोषं करोति तर्हि दण्डं स्थापयति। तर्हि दण्डं दातुं कोऽपि दानरूपेण न ददाति, बलेन स्वीकरोति। ओ मम दण्डमस्ति, एतद् भवन्तः कृपया स्वीकुर्वन्तु इति कृत्वा कोऽपि दानरूपेण, दानं दण्डभेदः अस्ति। दण्डे तु तत्र बलेन स्वीकरणमस्ति, दानं तु स्वयं ददाति। व्यवसर्गो दानम् इत्यर्थः। अत्र वीप्सा इति अर्थः नास्ति, अत्र वीप्सा विषयः नास्ति इति कृत्वा पुनः एतदुक्तम्। अन्यथा पुनः तदेव प्रश्नः, पूर्वेण सिद्धे किमर्थम् इदम् इत्यतः अवीप्सार्थम् इति। पूर्वसूत्रे वीप्सार्थे आसीत्, अत्र वीप्सा इति अर्थः तु नास्ति, वीप्सार्थः अत्र नास्ति।
अत्र तेन कारणेनैव उदाहरणे तत्र द्वि इति इत्यस्य वा तस्य द्विवारम् उच्चारणं न भवति। यत्र द्विवारम् उच्चारणं भवति तत्र वीप्सा इति अस्माभिः। तर्हि सूत्रार्थः स्पष्टः। सङ्ख्यातेः पादशब्दात् किं भवति? दण्ड व्यवसर्गयोः गम्ययोः, दण्डार्थे गम्यमाने दानार्थे च गम्यमाने वुन् स्यात् प्रकृतेः अन्तलोपश्च इति अस्ति। तर्हि द्वौ पादौ दण्डितः इति, द्वौ पादौ दण्डितः इति उदाहरणं तत्र अस्ति। द्वौ पादौ दण्डितः इत्यर्थे द्विपादशब्दः एवं पूर्वोक्तप्रकारेण तत्र द्वौ पादौ द्विपदिकाम् इति रूपं भवति। तत्र प्रक्रिया तु पूर्वमुक्तं तथैव अस्ति, भेदः नास्ति। तत्र द्वौ पादौ दण्डितः तस्य दो चतुर्थांश इत्युक्ते 1/4 1/4 तस्य दण्डः कृतः इत्युक्ते 1/2 कृतः इति तस्य दण्डः कृतः इति। द्विशतिकां व्यवसृजति, द्विशतिकां व्यवसृजति इति अपरम् उदाहरणं। द्वे शते व्यवसृजति इत्यर्थः, दानं करोति इत्यर्थः। द्वे शते व्यवसृजति इत्यर्थे, द्वे शते व्यवसृजति इत्यर्थे द्विशतिकां व्यवसृजति इति प्रयोगः। द्वे शते व्यवसृजति, द्विशतशब्दः, द्विशतशब्दात् वुन् भवति चेत् अक आदेशः, द्विशत अक, तत्र अन्तिम एतस्य लोपः अकारस्य, तर्हि द्विशत् अक द्विशतक। पुनः पूर्वं यदा उक्तं तद् इ इत्यादिकं टाप्, तदनन्तरं प्रत्ययस्तात् पूर्वस्य इदाप्यसुभः इति इकारः, तत्र पुनः तस्य द्वितीय एकवचने अं प्रत्यये एवं रूपं भवति। एतादृशं रूपम् अस्तु। दण्डव्यवसर्गयोश्च इत्यर्थः। स्थूलादिभ्यः प्रकारवचने कन्, पूर्वं प्रकारवचने जातीयर् प्रत्ययः अस्माभिः कृतः अस्ति, तस्य अपवादः अस्ति एषः। स्थूलादिभ्यः प्रकारवचने कन्, प्रकारः प्रकारं दर्शयति एवमस्ति इति। स्थूलादिभ्यः प्रकारः भेदः सादृश्यं च इति व्याख्यानात् इति मनोरमाकारः। प्रकारः नाम भेदः सादृश्यं च इति। तद्वति वर्तमानाद् यथायोगं कन् इत्यर्थः। तत्र एवमस्ति। स्थूलादिभ्यः प्रकारवचने तत्र एवं सूत्रार्थः भवति। स्थूलादि प्रातिपदिकेभ्यः प्रकारार्थे गम्यमाने कन् प्रत्ययः स्यात् इत्यर्थः। स्थूलादि प्रातिपदिकेभ्यः तत्र एतदस्ति खलु, गणपाठः द्रष्टव्यः भवति। स्थूलादिगणः भवति। स्थूलादिभ्यः प्रकारवचने कन् इत्यत्र स्थूल, अणु, माशेषु इत्यादि शब्दाः भवन्ति। तत्र यव इत्यादि भिन्न शब्दाः भवन्ति। तेभ्यः शब्देभ्यः, स्थूलादिगणपठितशब्देभ्यः प्रकारवचने प्रकारार्थे गम्यमाने किं भवति? प्रकारार्थे गम्यमाने कन् प्रत्ययः भवति इत्यर्थः। यदा उदाहरणं तत्र स्थूलकः इति उदाहरणं दत्तमस्ति। पुनः किमस्ति? स्थूलकः, अणुकः, एते सर्वे शब्दाः तत्र सन्ति। स्थूल, अणु इत्यादि तत्र अस्ति। तर्हि स्थूलकः इत्यस्य किं भवति? स्थूलप्रकारः अस्ति। स्थूलप्रकारः इत्यर्थे स्थूलशब्दात् कन् प्रत्ययः भूत्वा स्थूलकः इति रूपं भवति। स्थूलशब्दात् कन् इति कस्मिन् अर्थे? प्रकार इत्यर्थे भवति। स्थूलशब्द स्थूलप्रकारः, स्थूलप्रकारः इत्युक्ते सादृश्यम् इत्युक्ते स्थूलः इव बलवान् इत्यर्थः। स्थूलप्रकारः इत्युक्ते सादृश्यम् इति उक्तं खलु पूर्वं।
सादृश्यमिति उक्तं तत्र तत्र स्थूलः इव बलवान् इत्यर्थे तदेव स्थूलप्रकारः इति स्थूलकः इति स्थूलकः इति अणुकः अणु इव लघु अणुप्रकारः अणु इति शब्दात् कन् प्रत्ययः अणुक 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 इति शब्दः भवति तर्हि कन् प्रत्ययः प्रकारार्थे तत्र आगतः चञ्चद्बृहतोरुपसंख्यानम् इति वार्तिकमपि अस्ति तत्र चञ्चद्बृहतोरुपसंख्यानम् चञ्चद्बृहतोरुपसंख्यानम् तत्र द्वयोः शब्दयोः इतोपि उपसंख्यानं करणीयम् इति चञ्चत् शब्दः बृहत् शब्दः स्थूलादिगण अतिरिक्त स्थूलादिगणे ये शब्दाः भवन्ति तदुक्तं तदतिरिक्तः चञ्चत् शब्दस्य बृहत् शब्दस्य च उपसंख्यानं करणीयं प्रकारवचनेन सह कन् प्रत्ययः भवति इत्यर्थः चञ्चत् शब्दात् बृहत् शब्दात् च प्रकारार्थे गम्यमाने कन् प्रत्ययः करणीयः इति वार्तिकस्य अर्थः चञ्चत्कः इति चञ्चत् प्रकारः चञ्चन्निव तत्र अस्ति यदा चलदिव इत्यर्थे चञ्चत्कः इति प्रयोगः भवति चञ्चत्कः चलता हुआ इति तदा तादृशमित्यर्थे चञ्चत्कः इति चञ्चत् कान् चञ्चत्कः बृहदिव बृहन्निव बृहन्निव इत्यर्थे बृहत्कः बृहत् शब्दात् कन् प्रत्ययः बृहत्क बृहत्क इतोपि एकः शब्दः सुराया अहौ इति तत्र एकं वार्तिकम् इतोपि अस्ति सुराया अहौ गणसूत्रमस्ति प्रकारवचने कन् इति अहौ इत्युक्ते सर्पार्थः भवति यदि सर्पः अहौ एव इति नियमार्थमिदं तत्र एवमस्ति तत्र गणसूत्रमस्ति सुरकः इति सुरायाः इव अहिः सुरायाः इव अहिः तस्य आशयः कः इति न ज्ञातं मया अहमपि तस्य आशयं न अवगतवान् सुरा इति मद्यम् इत्यादिकं भवति पुरः अपरः कोऽपि अर्थः वा इति अहं न जानामि तस्मिन् विषये किञ्चित् द्रष्टव्यं भवति गणपाठे अस्ति तत् सुरा अहौ इति परन्तु तस्य विषये अधिकं विवरणं न दत्तमस्ति एनिवे तत्र सुरायाः अहौ एव इति नियमार्थमिदम् इति सुरायाः इव अहिः इति अर्थे सुरायाः इहि इति अहि इत्येव इव सुरायाः इव अहिः इत्यर्थे सुरा शब्दात् कन् प्रत्ययः भवति तर्हि सुरा शब्दस्य केणः इति सूत्रेण तत्र किं भवति केणः क परे अस्ति चेत् अणः ह्रस्वः भवति तर्हि सुरा इत्यस्य ह्रस्वः भवति तेन तत्र सुरकः इति रूपम् सुरायाः वर्णः रक्तवर्णः स्यात् कदाचित् भिन्नभिन्नवर्णस्य सुरा भवति सुरा इति अहं न जानामि सुरा सदैव स्यात् तस्य वर्णः एव स्यात् पुरातनकाले सुरा अनन्तरं यद् सोम इत्यादि भवति खलु यद् सर्वं तत्र भवति स्म तर्हि सुरा इति वस्तुतः मद्यमस्ति सोम इति मद्यं नास्ति तत्र एतत् किञ्चित् अम्लत्वम् आगच्छति सुरा मध्ये अम्लत्वम् आगच्छति सोम मध्ये अम्लत्वं नास्ति तर्हि सुरा तस्याः वर्णः रक्तवर्णः स्यात् तादृशवर्णयुक्त सर्पः इति स्यात् तादृशवर्णयुक्तः सर्पः इति स्यात् तस्य आशयः इति अहं भावयामि यथा चित्रपटे अस्ति न मध्ये रक्तवर्ण तथा न तत्तु इदानीन्तन मध्यानाम् एवं वर्णः भवति सुरा इति पुरातन तदस्ति खलु तस्य वर्णः कः इति वयं न जानीमः
मध्याह्ने बहुवर्णाः भवन्ति, तदा मद्यं तु सर्वदा रक्तवर्णेनैव भाव्यम् इति किमपि नास्ति। नीलवर्णस्यापि मद्यमस्ति, यदा किं वदामः स्फटिकवदपि अस्ति, यदा सामान्यवर्णस्य, यदा सर्ववर्णाः भवति, फ्लेवर् अस्ति, तद् यत् फ्लेवर् स्थापयति सः वर्णः, तत्र किमपि नास्ति। यदा भवन्तः भिन्नवर्णानां एतत् पातुं थम्स् अप् इत्यादिकं प्राप्नोति, तद् मिरण्डा इति एकवर्णः भवति, लिम्का इति एकवर्णः भवति, सर्वं फ्लवर्स् स्थापयति। परन्तु सुरा इति पुरातनकालस्य अस्ति, तत्रापि स्यात् एवमेव। तदि पुष्पाणाम् इत्यादिकं ततः निर्माणं कुर्वन्ति, सुरा इत्यादिकं। यदा महुआ इत्यादि पुष्पाणि भवन्ति, तद् किञ्चित् लहरी, तत् किञ्चित् एतद् भवति, मदं जनयति तेन कारणेन। परन्तु सुरा इति तत्र अम्लत्वं भवति, अत्र अम्लत्वं न भवति, सोम इति, तत् अनयोः मध्ये भेदः। तेन कारणेन सुरापानं निषिद्धमस्ति, सोमपानं तु शक्यते। देवाः अपि सोमपानं कुर्वन्ति इति वदति खलु। तर्हि सोमयागः अस्ति, तत्र सोमरसः भवति, तत्सर्वमस्ति तत्र, एवमस्ति। अस्तु, अग्रिमं सूत्रम्। अनत्यन्तगतौ तात् इति। अनत्यन्तगतौ तात्। अस्ति एवं अनत्यन्तगतौ तात् इति, तप्रत्ययान्तात् इत्यर्थः। तप्रत्ययान्तादर्थः न अत्यन्तगतौ इति, अनत्यन्तगतौ इति वा तदा स्यात्। भवति अत्यन्तगतिः, अशेषावयवसम्बन्धः। अत्यन्तगतिः इति माने परस्परं अशेषावयवसम्बन्धः इत्युक्ते पूर्णं, तत्र पूर्णसम्बन्धः भवति। तदभावः अनत्यन्तगतिः। तस्यां गम्यमानायां तान्तात् कन्नित्यर्थः। यत्र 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 छिन्नता भवति, यत्र भिन्नता भवति, तत्र तदेव अत्यन्तगति इत्युक्ते छिन्नभिन्नता इत्यादिकं किमपि न भवति, सरलं भवति। यत्र ब्रेक् भवति तत्र अनत्यन्तगति इत्युच्यते। अनत्यन्तगति इत्युच्यते। तदेव मनोरमायामस्ति, मनोरमायां दत्तमस्ति, पश्यतु। अत्यन्तगतिः अशेष अवयवसम्बन्धः, तदभावः अनत्यन्तगतिः। तस्यां गम्यमानायां क्तान्तात् कन् इत्यर्थः। क्तान्तात् कन् इत्यर्थः। तत्र पश्यतु, उदाहरणेन स्पष्टं भवति। कन् प्रत्ययविधायकं सूत्रं छिन्नकम् इति अस्ति। छिन्नकं मध्ये मध्ये कर्तितमस्ति इत्यर्थः। छिन्नकम् इति किञ्चित् अवयव अवच्छेदेन छिन्नम् इत्यर्थः। छिन्नमस्ति अर्थात् अत्यन्तगतिः नास्ति, मध्ये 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 कुत्रचित् छिन्नता अस्ति इति, तदर्थं छिन्नकम् इति वदति। छिन्नकम्, टुटफुट इत्यर्थः। यदा इदानीन्तन नवीन फैशन अस्ति, तादृशं छिन्नकं जीन्स् इत्यादिकम् आगच्छति। तद्दृष्ट्वा मम पुत्री तदा तादृशवस्त्रं धृतवती। अहं पृष्टवान्, भवत्याः एतावत् दारिद्र्यम् अभवत् वा? तर्हि सा माम् उक्तवती, एतद् इदानीन्तन फैशन अस्ति महोदय, भवान् न जानाति इति उक्तवान्। अस्तु, अहं न जानामि इति अङ्गीकृतवान्। किं कर्तुं शक्नोमि। तर्हि तस्य मध्ये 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 छिद्रं भवति। तर्हि छिन्नकं वस्त्रं, तर्हि छिन्नकं वस्त्रम् इति अनत्यन्तगतिः अस्ति। तत्र अनत्यन्तगतिः अस्ति। छिन्नकं नाम पूर्णं छिन्नकं न भवति, तदा दृश्यते, तदा छिन्नकमिव दृश्यते, तथा अस्ति। दृष्ट्वा मम आश्चर्यम् अभवत्। अस्तु, छिन्नकमिति, एवमेवं भिन्नकम् इति शब्दः, एवमेवं भिन्नकम् इति शब्दः, एवं भिन्नकमित्यपि तादृशमेव अस्ति। किञ्चित् भिन्नमिव, किञ्चित् भिन्नमिव इत्यर्थे भिन्नकम् इति। किञ्चित् भिन्नमिव इत्यर्थे भिन्नकम् इत्यर्थः। भिन्नशब्दात् कः प्रत्ययः भवति। छिन्नकं भिन्नकम् इति अस्ति। तावदेव अस्ति।
इदानीं वयं अत्र तिष्ठामः। बहु समयः जातः, घण्टाद्वयम् अभवत्। कण्टिन्यूस् चलति। अस्तु।